नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं पढ़मं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सौवसाहूणं एसो पञ्चणमुकारो सौवपावपणासनो मङ्गलानं च सर्वेसिं
मध्यमं हवै मङ्गलम् नमो हरिहन्ताणम् नमो सीताणम् नमो आयर्याणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ मङ्गलानं च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमुकारो सौवपावपणासनौ
मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणं नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्चणमुक्कारो सवपावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एषो पञ्च
चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहूणम् एसो पञ्चिणमोकारो सौव पावपणासनो मङ्गलानञ्च सावेसिं पढमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लो
సంవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానంచ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం నమో వజ్రాయాణం నమో లోయే సౌవసాహూణం ఏసో పంచణముకారో సౌవ పావపణాసనో మంగళానం చ సావేసిం పఢమం హవై మంగళం నమో అరిహంతాళం నమో సీతాళం నమో ఆయుర్యాణం
वचायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो सीतानं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वचायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सवपावपणासनो मङ्गलानं च सवेसिं पढमं
नमो सीताणं नमो अयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणं एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणं एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन् पढ़मं हवै मंगलम् नमो अरिहन्ताणं नमो सीताणं नमो आयरियाणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चनमोकारो सव पावपणासनो मङ्गलानं च सर्वेऽस्मिन्
अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो मङ्गलानं च सवेसिम् अधमं हवै मङ्गलम् नमो अरिहन्ताणम् नमो सीताणम् नमो आयरिहाणम् नमो वज्रायाणम् नमो लोये सौवसाहूणम् एषो पञ्चणमोकारो सौवपावपणासनो
मङ्गलानञ्च सावेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणं नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम् एषो पञ्चणमुकारो सौः पावपणासनो मङ्गलानञ्च सवेसिं पठमं हवै मङ्गलम् नमो हरिहन्ताणं नमो सीताणं नमो आयरिहाणं नमो वच्छायाणम् नमो लोये सवसाहुणम्
एसो पंच नमोकारो सौह पाव पणासनो मंगलानंच सवेसिम पढ़मं हवै मंगलम नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो लोए सवसाहुणं एसो पंच नमोकारो सौह पावपणासनो मंगलानं च सवेसिं पढ़मं हवै मंगलम् नमो अरिहंताणं नमो सीताणं नमो आयरियाणं नमो वच्छायाणं नमो
सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहुणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिम् पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं
एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणम् नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणम् नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीताणं नमो आयर्याणं नमो वज्रायाणम् नमो लोये सवसाहूणम् एसो पञ्चणमुकारो सव पावपणासनो मङ्गलानञ्च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सीता
ஆயரியானம் நமோ வஜ்ஜாயானம் நமோலோ ஏசவசாஹுணம் ஏசோ பஞ்சணமோக்காரோ சவ பாவபணாசனோ மங்களானஞ்ச சவேசிம் பட்மம் ஹவை மங்களம் நமோ அரிஹந்தாணம் நமோ சித்தாணம் நமோ ஆயரியாணம் நமோ வஜ்ஜாயாணம் நமோலோ ஏசவசாஹுணம் ஏசோ பஞ்சணமோக்காரோ சவ பாவபணாசனோ மங்களானஞ்ச சவேசிம் பட்மம் ஹவை மங்களம் மங்களானஞ்ச சவேசிம் பட்மம் ஹவை மங்களம்.